श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे षष्टितमः सर्गः। भृशमाव्रजमानस्य तस्याधो वामलोचनम् प्रास्फुरच्चास्खलद्रामः वेपथुश्चास्य जायते। उपालक्ष्य निमित्तानि चोशुभानि मुहुर्मुहुः अपि क्षेमं नु सीतायाः इति वै व्याजहार च। त्वरमाणो जगामाथ सीतादर्शनलालसः शून्यमावसथं दृष्ट्वा बभूवोद्विग्नमानसः। उद्भ्रमन्निव वेगेन विक्षिपन् रघुनन्दनः तत्र तत्रोटजस्थानम् अभिवीक्ष्य समन्ततः ददर्श पर्णशालाञ्च रहितां सीतया तदा श्रिया विरहितां ध्वस्तां हेमन्ते पद्मिनीमिव। रुदन्तमिव वृक्षैश्च म्लानपुष्पमृगद्विजम् श्रियाविहीनं विध्वस्तं संत्यक्तवनदेवतम्। विप्रकीर्णाजिनकुशं विप्रविद्धब्रुसीकटं दृष्ट्वा शून्यं निजस्थानं विललाप पुनः पुनः। हृता मृता वा नष्टा वा भक्षिता वा भविष्यति निलीनाप्यथवा भीरुः अथवा वनमाश्रिता। गता विचेतुं पुष्पाणि फलान्यपि च वा पुनः अथवा पद्मिनीं याता जलार्थं वा नदीं गता। यत्नात् मृगयमाणस्तु नाससादवने प्रियां शोकरक्ते क्षणः शोकात् उन्मत्त इव लक्ष्यते। वृक्षाद्वृक्षं प्रधावन् सः गिरेरद्रिं नदात् नदीं बभूव विलपन् रामः शोकार्णवपरिप्लुतः। अपि काचित् त्वया दृष्टा सा कदम्बप्रिया प्रिया कदम्ब यदि जानीषे शंस सीतां शुभाननाम्। स्निग्धपल्लवसङ्काशा पीतकौशेयवासिनी शंसस्व यदि वा दृष्टा बिल्वोपमस्तनी। अथवार्जुनशंसत्वं प्रियां तामर्जुनप्रियां जनकस्य सुता भीरुः यदि जीवति वा न वा। ककुभः ककुभोरूं तां व्यक्तं जानाति मैथिलीं यथा पल्लवपुष्पाढ्यः भाति ह्येष वनस्पतिः। भ्रमरैरुपगीतश्च यथा द्रुमवरो ह्ययम् येष व्यक्तं विजानाति तिलकस्तिलकप्रियाम्। अशोक
शोकापनुदा शोकोपहतचेतसं त्वन्नामानं कुरु क्षिप्रं प्रिया सन्दर्शनेन माम्। यदि ताल त्वया दृष्टा पक्वतालफलस्थनी कथयस्व वरारोहां कारुण्यं यदि ते मयि। यदि दृष्टा त्वया सीता जम्बूफलोपमां प्रियां यदि विजानीषे निःशङ्कं कथयस्व मे। अहो त्वं कर्णिकाराद्या सुपुष्पैः शोभसे भृशं कर्णिकारप्रिया साध्वी शंसदृष्टा प्रिया यदि। चूतनीपमहासालान् पनसान् कुरवान् धवान् दाडिमान् अनसान् गत्वा दृष्ट्वा रामो महायशाः। मल्लिका माधवीश्चैव चम्पकान् केतकीस्तथा पृच्छन् रामो वने भान्तः उन्मत्त इव लक्ष्यते। अथवा मृगशाबाक्षीं मृगजानासि मैथिलीं मृगविप्रेक्षणीकान्ता मृगीभिः सहिता भवेत्। गज सा गजनासोरुः यदि दृष्टा त्वया भवेत् तां मन्ये विदितां तुभ्यम् आख्याहि वरवारणा। शार्दूल यदि सा दृष्टा प्रिया चन्द्रनिभानना मैथिली मम विस्रब्धं कथयस्व न ते भयम्। किं धावसि प्रिये दूरे दृष्टासि कमले क्षणे वृक्षैराच्छाद्य चात्मानं किं मां न प्रतिभाषसे। तिष्ठ तिष्ठ वरारोहे न तेऽस्ति करुणामयी नात्यर्थं हास्यशीलासि किमर्थं मामुपेक्षसे। पीतकौसेयकेनासि सूचिता वरवर्णिनी धावन्त्यपि मया दृष्टा तिष्ठ यद्यस्ति सौहृदम्। नैव सा नूनमथवा हिंसिता चारुहासिनी कृच्छ्रप्राप्तं न मां नूनं यथोपेक्षितुमर्हति। व्यक्तं सा भक्षिता बाला राक्षसैः पिसिता शनैः विभज्याङ्गानि सर्वाणि मया विरहिता प्रिया। नूनं तच्छुभदन्तोष्ठं सुनासं चारुकुण्डलं पूर्णचन्द्रनिभं ग्रस्तं मुखं निष्प्रभतां गतम्। सा हि चम्पकवर्णाभा ग्रीवा ग्रैवेयशोभिता कोमला विलपन्त्यास्तु कान्ताया भक्षिता शुभा। नूनं विक्षिप्यमाणौ तौ बाहू पल्लवकोमलौ
भक्षितौ वेपमानाग्रौ सहस्ताभरणाङ्गदौ मया विरहिता बाला रक्षसां भक्षणाय वै सार्थेनेव परित्यक्ता भक्षिता बहुबान्धवा हा लक्ष्मण महाबाहो पश्यसि त्वं प्रियां क्वचित् हा प्रिये क्व गता भद्रे हा सीतेति पुनः पुनः इत्येवं विलपन् रामः परिधावन् वनाद्वनं क्वचिदुद्भ्रमते वेगात् क्वचिद्विभ्रमते बलात् क्वचिन्मत्त इवा भाति कान्तान्वेषणतत्परः स वनानि नदीः शैलान् गिरिप्रश्रवणानि च काननानि च वेगेन भ्रमत्यपरिसंस्थितः तथा स गत्वा विपुलं महद्वनं परीत्य सर्वं त्वथ मैथिलीं प्रति अनिष्ठिताशः स चकारमार्गणे पुनः प्रियायाः परमं परिश्रमम् इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे षष्टितमः सर्गः।